लक्ष्मीनारायणाय नमः। ॐ श्रीरामकृष्णमारुत्यादिरूपाय नमः। ॐ शेषशायिने नमः। ॐ गोदावरीतटशिरिडीवासिने नमः। ॐ भक्तहृदयालयाय नमः। ॐ सर्वहृद्वासिने नमः। ॐ भूतावासाय नमः। ॐ भूतभविष्यद्भाववर्जिताय नमः। ॐ कालातीताय नमः। ॐ कालाय नमः। ॐ कालकालाय नमः। ॐ कालदर्पदमनाय नमः। ॐ मृत्युञ्जयाय नमः। ॐ अमर्त्याय नमः। ॐ मर्त्याभयप्रदाय नमः। ॐ जीवाधाराय नमः। ॐ सर्वाधाराय नमः। ॐ भक्तावनसमर्थाय नमः। ॐ भक्तावनप्रतिज्ञाय नमः। ॐ अन्नवस्त्रदाय नमः। ॐ आरोग्यक्षेमदाय नमः। ॐ धनमाङ्गल्यदाय नमः। ॐ बुद्धिसिद्धिदाय नमः। ॐ पुत्रमित्रकलत्रबन्धुदाय नमः। ॐ योगक्षेममवहाय नमः। ॐ आपद्बान्धवाय नमः। ॐ मार्गबन्धवे नमः। ॐ भुक्तिमुक्तिसर्वापवर्गदाय नमः। ॐ प्रियाय नमः। ॐ प्रीतिवर्धनाय नमः। ॐ अन्तर्यानाय नमः। ॐ सच्चिदात्मने नमः। ॐ आनन्ददाय नमः। ॐ आनन्ददाय नमः। ॐ परमेश्वराय नमः। ॐ ज्ञानस्वरूपिणे नमः। ॐ जगतः पित्रे नमः। ॐ भक्तानां मातृदातृपितामहाय नमः। ॐ भक्ताभयप्रदाय नमः। ॐ भक्तपराधीनाय नमः। ॐ भक्तानुग्रहकातराय नमः। ॐ शरणागतवत्सलाय नमः। ॐ भक्तिशक्तिप्रदाय नमः। ॐ ज्ञानवैराग्यदाय नमः। ॐ प्रेमप्रदाय नमः। ॐ संशयहृदयदौर्बल्य पापकर्मवासनाक्षयकाराय नमः। ॐ हृदयग्रन्थभेदकाय नमः। ॐ कर्मध्वंसिने नमः। ॐ शुद्धसत्त्वस्थिताय नमः। ॐ गुणातीतगुणात्मने नमः। ॐ अनन्तकल्याणगुणाय नमः। ॐ अमितपराक्रमाय नमः। ॐ जयिने नमः। ॐ जयिने नमः। ॐ दुर्दर्शाक्षोभ्याय नमः। ॐ अपराजिताय नमः। ॐ त्रिलोकेषु अभिघातगतये नमः। ॐ अशक्यर।